श्रीमद् रामायणे युद्धकाण्डे द्व्यशीतिति समस्सर्गः। श्रुत्वा तु भीमनिर्ह्रादं शक्रासनि समस्वनं वीक्षवाणादिशः सर्वा दुद्रुवुर्वानरर्षभाः। तानुवाच ततः सर्वान् हनुमान् मारुतात्मजः विषण्णवदनान् दीनां स्रस्त्रा विद्रवतस्पृतको कस्मात् विषण्णवदना विद्रवद्विवद्विप्लवङ्गमाः। त्यक्तयुद्धसमुत्साहो शूरत्वं क्वनु गतम् पृष्ठतोऽनुव्रजत्वं मामग्रतो यान्तमाहवे शूरैरभिजनोपेतैर्युक्तं हि निवर्तितुम् एवमुक्त्वा सुसंहृष्टा वायुपुत्रेण वानराः शैलशृङ्गान्यागांश्चैव जगृहुर्पृष्ठमानसाः। अभिपेतुश्च गर्जन्तो राक्षसान् वानरर्षभाः परिवार्य हनूमन्तमन्वयुश्च महाकवे सतैर्वानरमुख्यैश्च हनुमान् सर्वतो वृतः हुतासन इवार्चिष्मा नदकश्चत्रुवाहिनी स राक्षसानां कदनं चकार सुमहाकपिः वृतो वानरसैन्येन कालान्तकयमोपमः स तु कोपेन चाविष्टः शोकेन च महाकपिः हनुमान् रावणिरथे पातयन् महतीं शिलाम् तमापतन्तीं दृष्ट्वैव रथः सारथिना तथा विधेया स्वसमायुक्तः सुदूरमपवाहितः तमिन्द्रजितमप्राप्य रथस्थं सकसारथिं विवेश धरणीं भित्त्वा सा शिला व्यर्थमुद्यता पातितायां शिलायां तु रक्षसां व्यथिता च मुहुः निपतञ्चाच शिलया राक्षसामधिता पृशम् तमभ्यधावन् सतन्तका काननौकसका ते ध्रुवांश्च महावीर्यागिति शृङ्गाणि चोद्यताः क्षिपन्तीन्द्रजितः सङ्ख्ये वानरा भीमविक्रमाः वृक्षशैलमहावर्षं विसृजन्तः क्लवङ्गमाः शत्रूणां कथनं चक्रुर्नेदुश्च विविधैः स्वनैः वानरैस्तैर्महावीर्यैर्घोररूपाणि साचराः वीर्यादविहता वृक्षैर्व्यवेष्टन्तः रणाजिरे स्वसैन्यमभिवीक्ष्याथ वानरार्तितमिन्द्रजितो प्रगृहीतायुधः क्रुद्धः परानभिमुखो ययौ ससरौघा नवस्पृजन् स्वसैन्येनाभिसंवृतः जघान कपिशार्दूलान् सुबहुन् द्रष्टविक्रमः शूलैरसनिभिखड्गैः पट्टसैकूटमुत्करैः ते चाप्यनुचरास्तस्य वानरान् जघ्नुरोजसा सस्कन्धविटपैः सालैः शिलाभिश्च महाबलः हनुमान् कथनं चक्रे राक्षसां भीमकर्मणां स निवार्य परानीकस्मब्रवीत्तान् वनौकसका हनुमान् सन्निवर्तत्वं न साध्यमिदं बलं त्यक्त्वा प्राणान् विवेष्टन्तो रामप्रियचिकीर्षवः यन्निमित्तं हि युज्यामो हता सा जनकात्मजा इमर्थं हि विज्ञाप्य रामं सुग्रीवमेव च तौ यत्प्रतिविधास्येति तत्करिष्यामहे वयम् इत्युक्त्वा वानरश्रेष्ठो हरय वारयन् सर्ववानरान् शनैरसंत्रस्तः सबलः सन्यवर्तत ततः प्रेक्ष्य हनुमन्तं प्रजन्तं यत्र राघवः सखेतुकामो दृष्टात्मा गतश्चैत्य
निकुम्भिलाम् निकुम्भिलामधिष्ठाय पावकं जघुवेन्द्रजितु यज्ञभूम्यां तु विधिवत् पावकस्तेन रक्षसा हुयमानः प्रचज्वालमांशोणितभुक्तदा शोचिक्पिनन्दो ददृसि होमशोणिततर्पितः सन्ध्यागत इवादित्यसुतीव्रोऽग्निः समुत्थितः अथीन्द्रचित्राक्षसभूतये तु जगावहव्यं विधिना विधानवितु दृष्ट्वा व्यतं तिष्ठतच्चक राक्षसास्ते महासमूहेषु नयानयज्ञाः इति श्रीमद् रामायणे युद्धकाण्डे 80तमः सर्गः।